मावह मादयस्वस्वाः आकृतं वृषभपक्षे हव्यम् आरुदायते मदुक्षरन्ति सिन्धवः माध्वेर्नः सन्तोषधेः मधुनक्तमुदोचसि मधुमत्पार्थिवग्म्रजः मधुद्योरस्तु नः पिता मधुमानो वनस्पतिर्मधुमाँ अस्तु सूर्यः माध्वीर्गावो भवन्तु नः स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवे एतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाँ अदाभ्यः पयादि पञ्चामृतस्नानं समर्पयामि पयादि पञ्चामृतस्नानानन्तरेण पुनः शुद्धोदकस्नानं गन्धादि नित्यमुष्टाङ्गरेषणे ईश्वरीं सर्वभूतानन्दमिहापये श्रियमान् वेदा पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपां पुष्पवान् प्रजावान् पशुमान् भवति ष्टामय भवस्तान ऊर्जेतधातना महेर्णाय चक्षसे यो वशिवनमोरजस्तस्य भाजयते हनः उषतेरिव मातरः तस्मारङ्गमामवो यस्य क्षयाय जन्मथा ओम अपवित्र पवित्रो वा सर्वावस्थागतो विवा यस्परे पुण्डरेकाक्षं सबाह्याभ्यन्तरश्रुति गन्धादिपञ्चरत्नस्नानं समर्पयामि ओम गन्धद्वारा दुरादर्शान् नित्यपुष्टाङ्गरेषणे योपां पुष्पं वेदा पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पवान् प्रजावान् पशुमान् भवति पुष्पवान् प्रजावान् पशुमान् भवति गन्धो ऊर्जेतधातनाथमोरसस्तस्य भाजय देहनः उषतेरिव मातरः यासु जातः कश्यपो यास्विन्द्रः अग्नियागर्भन्धतिरे विरोपास्ताना पश्यग्युः सोनापबन्धो भागो राजा वरुणो यादिमध्ये सत्यानृते अवपश्यञ्जनानां यो या पावकास्ताना पश्यग्युः सोनापबन्धो देवादिव कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ते या पृथिवी सौनन्द्य शुक्रा बेबी सौ न